ॐ अथ श्रीहयग्रीवस्तोत्रम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। स्वतः सिद्धं शुद्धस्फटिकमणिभोभृत्प्रतिभटं सुधासद्रीचेभृद्युतिविरवदा तत्त्रिभुवनम् अनन्तैस्त्रय्यन्तेरनुविदितहेषाहलहलं हताशेषावद्यं हयवदनमीडीमहिमः समाहारः साम्नां प्रतिपदमृचां धाम यजुषां लयः प्रत्यूहानां लहरिविततिर्बोधजलधेः कथादर्पक्षुभ्यत्कथककुलकोलाहलभवं हरत्वन्तर्ध्वान्तं हयवदनहेषाहलहलः प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जनश्रीरपूर्वा वक्त्री वेदान् भातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये। अपौरुषेयैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः। दाक्षिण्यरम्या गिरिशस्य मूर्तिर्देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः। मन्दो भविष्यन्नियतं विरिञ्चो वाचां निधेर्वञ्चितभागधेयः दैत्यापनीतान्दययैव भूयोऽप्यध्यापयिष्यो निगमान्न चेत्त्वं वितर्कदोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं तेनैव द्रेव त्रिदशेश्वराणाम् अस्पृष्टदोलायितमाधिराज्यम् अग्नौ समिद्धार्चिषिषप्ततन्तो रातस्थिवान् मन्त्रमयं शरीरम् अखण्डसारैर्हविषां प्रदानैः आप्यायनं व्योमसदां विधत्से यन्मूलमीदृक्प्रतिभाति तत्त्वं यामूलमाम्नाय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वास्तामक्षरामक्षरमात्रिकान्ते अव्याकृताद्व्याकृतवानसि त्वं नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां च रमां प्रतिष्ठां वागीश्वरत्वां त्वदुपज्ञवाचः मुग्धेन्दुनिष्यन्दविलोभनीयां मूर्तिं तवानन्दसुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरोभागविवादभाजः किं कुर्वते तस्य गिरो यथार्हम् अपेक्षणार्धं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैर्मयूखैः वाचां प्रवाहय निवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते स्वामिन् भवध्यानसुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दथुमङ्कुरन्तं स्वामिन् प्रतीचारिदयेन धन्यास्त्वध्यानचन्द्रोदयवर्धमानम् अमान्तमानन्दपयोधिमन्तः
पयोभिरक्ष्णां परिवाहयन्ति स्वैरानुभावास्त्वदधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाततरन्ति मायां वैहारिकीं मोहनपिच्छिकां ते प्राङ्निर्मितानां तपसां विपाकाः प्रत्यग्रनिःश्रेयससम्पदो मे समेधिसीनस्तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कणानान् भूयान् प्रसादो मयि नाथ भूयात् परिस्फुरन्नूपुरचित्रभानो प्रकाशनिर्धूततमोऽनुषङ्गां पदद्वयीं ते परिचिन्महेन्दः प्रबोधराजीवविभातसन्ध्यां त्वत्किङ्करालङ्करणोजितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनूपुरन्ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभादसांस्थान् सन्दुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रा मधुरं करं ते चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाथकरं त्वदीयं ज्ञानामृतोदञ्चललालसानां लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोः अरुणैः प्रकाशैः प्रबालसङ्गातमिवोद्वहन्तं विभावये देव सपुस्तकं ते वामं करं दक्षिणमाश्रितानां तमांसि भीत्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुषश्चकोरान् निशामये त्वां नवपुण्डरीके शरद्धने चन्द्रमिव स्फुरन्तं दिशन्तु मे देव सदा त्वदीया दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुं विशेषवित्पारिषदेषु नाथ विदग्धगोष्ठी समराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्रान् जह्वाग्रसिंहासनमभ्युपेयाः त्वां चिन्तयस्त्वन्मयतां प्रपन्नस्त्वामुद्गृणन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेदिशीया स्वच्छन्दवादाहवबद्धशूरः नानाविधानामगतिः कलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथपरिग्रहाय नवं नवं पात्रमहं दयायाः अकम्पनीयान्यपनीतिभेदैः अलङ्कृषीरन् हृदयन्मदीयं शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि संयन्ति तव प्रसादात् व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः आम्लानः श्रीरमृतविशदैः अंशुभिः प्लावयन् माम् आविर्भूयादनगमहिमा मानसे वागधीशः वागर्थसिद्धिहेतोः पठतः हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेताम् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।
इति श्रीकवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रश्रीमद्वेङ्कटनाथस्य वेदान्तदेशिकाचार्यस्य कृतिषु श्रीहयग्रीवस्तोत्रं सम्पूर्णम्।